10th shloka words. आशापाश आशापाश क्लेशविनाशं क्लेशविनाशं will join. आशापाशक्लेशविनाशं आशापाशक्लेशविनाशं विदधानां विदधानां। Full line. आशापाशक्लेशविनाशं विदधानां आशापाशक्लेशविनाशं विदधानां पादाम्भोज पादाम्भोज ध्यानपराणां ध्यानपराणां will join. पादाम्भोज ध्यानपराणां पादाम्भोज ध्यानपराणां पुरुषाणां पुरुषाणां। Full line. पादाम्भोज ध्यानपराणां पुरुषाणां पादाम्भोज ध्यानपराणां पुरुषाणां ईशां ईशां ईशार्धाङ्गहरां ईशार्धाङ्गहरां तां ताम् अभिरामां अभिरामां। Full line. ईशां ईशार्धाङ्गहरां ताम् अभिरामां ईशां ईशार्धाङ्गहरां ताम् अभिरामां गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे। आशापाशक्लेशविनाशं विदधानाम् आशापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणां पादाम्भोजध्यानपराणां पुरुषाणां ईशां ईशार्धाङ्गहरां ताम् अभिरामाम् ईशां ईशार्धाङ्गहरां ताम् अभिरामाम् गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे। Full shloka. आशापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणां ईशां ईशार्धाङ्गहरां ताम् अभिरामां गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे गौरीम् अम्बाम् अम्बुरुहाक्षीम् अहमीडे।